अथ सूर्यस्य अष्टोत्तरशतनामस्तोत्रप्रारम्भः। धौम्य उवाच, ॐ सूर्योर्यमा भगस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्दाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणो यमः। वैद्यतो जाठरश्चाग्नि रैन्धनस्तेजसाम्पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्तश्च क्षपायामस्तथा क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोऽनुदः। वरुणः सागरांशश्च जीमूतो जीवनारिः। भूताश्रयो भूतपतिः सर्वदेव नमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातु निषेवितः। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। प्रजाद्वारं सर्गद्वारं मोक्षद्वारं त्रिविष्टरम्। दाहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयम्भुवा। सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभम् प्रणिपतितोऽस्मि हिताय भास्करम्। सूर्योदयेयः सुसमाहितः पठेत् सपुत्रदारान्धनरत्नसञ्चयम्। लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेच्छुद्धमनाः समाहितः। विमुच्यते शोकदवाग्निसागराल्लभेत कामान् मनसा यथेप्सितान्। इति श्रीमन्महाभारते वनपर्वणि धौम्ययुधिष्ठिरसंवादे श्रीसूर्यस्याष्टोत्तरशतनामस्तोत्रं समाप्तम्।